గోవింద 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 गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। एवोभयतः परिगृह्य यजमानः परिगृह्येति परिगृह्य यजमानो वा अवरुन्धे रुन्धे पुरोडाशेन वै देवाः अमुष्मिल्लोके लोक आर्ध्रुवन् चरुणास्मिन् यः कामयेतामुष्मिन् लोके लोकरुध्नुयामिति स पुरोडाशं कुर्वीतामुष्मिन्नेव लोके लोकरुध्नोति यदष्टाकपालः अष्टाकपालस्तेन अष्टाकपाल इत्यष्टाकपालः तेनाग्नेयो यत्त्रिकपालः त्रिकपालस्तेन त्रिकपाल इति त्रिकपालः तेन वैष्णवः समृद्ध्यै समृद्ध्या इति समृद्ध्यै यः कामयेतास्मिन् लोके लोकरुध्नुयामिति सः चरुं कुर्वीताग्नेर्घृतं तस्माच्चरुः कार्योऽस्मिन्नेव लोके लोकरुध्नोत्यादित्यः आदित्यो भवतीयं वै वा अस्यामेव प्रतिष्ठति अथो अस्यामेव यज्ञं तनुते यः यो वै संवत्सरमुख्यं संवत्सरमिति संवत्सरम् उख्यमभृत्वा अग्निं चिनुते यथा सामी गर्भो वपद्यते
अवपद्यते तादृक् अवपद्यत इत्यवपद्यते तादृगेव एव तत् तदार्तिम् आर्तिमा आर्च्छेत् ऋच्छेत् वैश्वानरम् द्वादशकपालम् पुरस्तात् द्वादशकपालमिति द्वादशकपालम् पुरस्तान्निः निर्वपेत् वपेत् संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निर्वैश्वानरः वैश्वानरो यथा संवत्सरम् संवत्सरमाप्त्वा संवत्सरमिति संवत्सरम् आप्त्वा काले काल आगते विजायते आगत इत्यागते विजायत एवम् विजायत इति विजायते एवमेव एव संवत्सरम् संवत्सरमाप्त्वा संवत्सरमिति संवत्सरम् आप्त्वा काले काल आगतेऽग्निम् आगत इत्यागते अग्निम् चिनुतेन नार्तिम् आर्तिमा आर्च्छति ऋच्छत्येषा एषा वै वा अग्नेः अग्नेर्प्रिया प्रिया तनोर्यद् यद्वैश्वानरः वैश्वानरः प्रिया एवास्य अस्य तनुवमव अवरुन्धे रुन्धे त्रीण्येतानि हवीगुंषि भवन्ति त्रय इमे लोका येषाम् लोकानागुं रोहायेति रोहाय प्रजापतिः प्रजापतिरिति प्रजापतिः प्रजा सृष्ट्वा प्रजा इति प्राजाः सृष्ट्वा प्रेणानो प्राविशत् अविशत्ताभ्यः पुनः सम्भवितुम् सम्भवितुमिति सम्भवितुम् नाशक्नोत् सः सोऽब्रवीत् रुद्धवदित् इत्सः स यः यो मेदः इतः पुनः सञ्चिनवदिति संचिनवत् इति तम् देवाः समचिन्वन्ततः ततो वै ते आर्ध्रुवन् यत्समचिन्वन्तत् समचिन्वन्निति अचिन्वन् तच्चित्यस्य चित्यत्वम् यः चित्यत्वमिति चित्यात्वम् य एवम् विद्वानग्निम् चिनुत रुद्रोत्येव कस्मैकम्
कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुरग्निवान् अग्निवानसानि अग्निवानित्यग्निवान् असानीति इति वै वा अग्निः अग्निश्चीयते चीयते अग्निवान् अग्निवानेव अग्निवानित्यग्निवान् एव भवति भवति कस्मै कस्मैकम् कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुर्देवाः देवा मा वेदन्न वेदन्निति इति वै वा अग्निः अग्निश्चीयते चीयते विदुः विदुरेनम् एनम् देवाः देवाः कस्मै कस्मैकम् कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुर्गृही गृह्यसानि असानीति इति वै वा अग्निः अग्निश्चीयते चीयते गृही गृह्येव एव भवति भवति कस्मै कस्मैकम् कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुः पशुमान् पशुमानसानि पशुमानिति पशुमान् असानीति इति वै वा अग्निः अग्निश्चीयते चीयते पशुमान् पशुमानेव पशुमानिति पशुमान् एव भवति भवति कस्मै कस्मैकम् कमग्निः अग्निश्चीयते चीयत इति इत्याहुः आहुः सप्त सप्तमा मा पुरुषाः पुरुषा उपजीवान् जीवानिति इति वै वा अग्निः अग्निश्चीयते चीयते त्रयः त्रयः प्राञ्चः प्राञ्चस्त्रयः त्रयः प्रत्यञ्चः प्रत्यञ्च आत्मा आत्मा सप्तमः सप्तम एतावन्तः एतावन्त एव एवैनम् एनममुष्मिन् अमुष्मिल्लोके लोक उपजीवन्ति जीवन्ति प्रजापतिः प्रजापतिरग्निम् प्रजापतिरिति प्रजापतिः अग्निमचिकीषत अचिकीषत तम् पृथिवी पृथिव्यब्रवीत् अब्रवीन्ना न मयि मय्यग्निम् अग्निम् चेष्यसे चेष्यसेति अतिमा मा धक्ष्यति धक्ष्यति सा त्वादिदह्यमाना अतिदह्यमाना अतिदह्यमानेत्यतिदह्यमाना धविष्ये सः स पापीयान् भविष्यसीति इति सः सोऽब्रवीत् अब्रवीत् तथा वै वा अहम् करिष्यामि यथा त्वा नादिदक्ष्यति
अधिधक्ष्यतीति अधिधक्ष्यतीत्यधिधक्ष्यति इति सः स इमामभि अभ्यमृषत् अमृषत् प्रजापतिः प्रजापतिस्त्वा प्रजापतिरिति प्रजापतिः त्वा साधयतु तया देवतयाङ्गिरस्वत् अंगिरस्वद्ध्रुवा ध्रुवा सीदेति इमामेव एवेष्टकाम् इष्टकान् कृत्वोपा उपाधत्ता अधत्तानदिदाहाय अनदिदाहाय यद् अनदिदाहायेत्यनदिदाहाय यत्प्रति प्रत्यग्निम् अग्निम् चिन्वीत तत् अभिमृषेत् प्रजापतिः प्रजापतिस्त्वा प्रजापतिरिति प्रजापतिः त्वा साधयतु तया देवतयाङ्गिरस्वत् अंगिरस्वद्ध्रुवा ध्रुवा सीदेति इमामेव एवेष्टकाम् इष्टकाम् कृत्वोपा उपधत्ते नदिदाहाय अनदिदाहाय प्रजापतिः अनदिदाहायेत्यनदिदाहाय प्रजापतिर्कामयता प्रजापतिरिति प्रजापतिः अकामयत प्रजायेय जायेयेति इति सः स अपश्यत्तम् तगो संवत्सरमभिभः संवत्सरमिति संवत्सरम् अभिभस्ततः ततो वै सः स प्राजायत तस्मात् संवत्सरम् भार्यः संवत्सरमिति संवत्सरम् भार्यः प्रैव एव जायते तम् वसवो अब्रुवन् त्वमजनिष्ठाः अजनिष्ठा वयम् प्रजायामः इति तम् वसुभ्य इति वसुभ्यः प्रायच्छत् अयच्छत्तम् त्रीण्यहान्यभिभरुः अभिभरुस्तेन त्रीणि च शतान्यसृजन्त असृजन्त त्रयस्त्रिगुंशतम् च त्रयस्त्रिगुंशतमिति त्रिगुंशतम् च तस्मात् त्र्यहम् भार्यः त्र्यहमिति अहम् भार्यः प्रैव एव जायते तान् रुद्रा अब्रुवन् यूयमजनिध्वम् वयम् प्रजायामः इति तगो रुद्रेभ्यः प्रायच्छन्
अयच्छन्तं तगुषट् षडहानि अहान्यभिभरुः अभिभरुस्तेन तेन त्रीणि त्रीणि च शतानि शतान्यसृजन्त असृजन्त त्रयस्त्रिगुंशतम् त्रयस्त्रिगुंशतम् च त्रयस्त्रिगुंशतमिति त्रयः त्रिगुंशतम् च तस्मात् षडहम् भार्यः षडहमिति षड् अहम् भार्यः प्रैव एव जायते तानादित्याः आदित्या अब्रुवन् यूयमजनिध्वम् वयम् जायामः इति तमादित्येभ्यः प्रायच्छन् अयच्छन्तम् तम् द्वादशाहानि अहान्यभिभरुः अभिभरुस्तेन त्रीणि च शतानि शतान्यसृजन्त असृजन्त त्रयस्त्रिगुंशतम् च त्रयस्त्रिगुंशतमिति त्रयः त्रिगुंशतम् च तस्मात् द्वादशाहम् भार्यः द्वादशाहमिति द्वादश अहम् भार्यः प्रैव एव जायते तेन वै ते सहस्रमसृजन्त उखागुं सहस्रतमीयः सहस्रतमीमिति सहस्रतमीम् य एवमुख्यम् उख्यगुं सहस्रम् वेद प्रसहस्रम् पशूनाप्नोति आप्नोतीत्याप्नोति यजुषा वै वा एषा क्रियते यजुषा पश्यते यजुषा विमुच्यते यदुखा सा वै वा एतर्हि यातयाम्नि सा यातयाम्नीति यातयाम्नि सा न पुनः प्रयुज्येति प्रायुज्या इत्याहुः आहुरग्ने युक्ष्वा हि ये तव युक्ष्वा हि देवहूतमागु इति देवहूतमानिति देवहूतमान् उखायाम् जुहोति तेनैव एनाम् पुनः प्रयुङ्क्ते तेन अयातयाम्नि यः अयातयाम्नीत्ययातयाम्नि यो वै वा अग्नियोगे योग आगते युरक्ति आगत इत्यागते
युनक्ति युङ्क्ते युङ्क्ते युञ्जानेषु युञ्जानेष्वग्ने अग्ने युक्ष्वा युक्ष्वा हि ये तव तव युक्ष्वा युक्ष्वा हि देवहूतमान् देवहूतमातु इति देवहूतमानिति देवहूतमान् इत्याह आहैषः एष वै वा अग्नेः अग्नेर्योगः योगस्तेन तेनैव एवैनम् एनं युनक्ति युनक्ति युङ्क्ते युङ्क्ते युञ्जानेषु युञ्जानेषु ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न्यङ् अग्निश्चेतव्या चेतव्या उत्ताना उत्ताना इति उत्ताना इत्युतो ताना इति वयसां वै वा एषः एष प्रतिमया चीयते प्रतिमयेति प्रतिमया चीयते यदग्निः अग्निर्यद् यञ्जम् चिनुयात् पृष्ठितः पृष्ठित एनमाहुतयः आहुतयर्च्छेयुः आहुतय इत्याहुतयः रच्छेयुर्यद् यदुत्तानम् उत्तानम् न उत्तानमित्युत्तानम् न पतितुम् शक्नुयादसुवर्ग्यः असुवर्ग्योऽस्य असुवर्ग्य इत्यसुवर्ग्यः अस्य स्यात् प्राचीनमुत्तानम् उत्तानम् पुरुषशीर्षम् उत्तानमित्युत्तानम् पुरुषशीर्षमिति पुरुषशीर्षम् उपदधाति दधाति मुखतः एवैनम् एनमाहुतयः आहुतयऋच्छन्ति आहुतय इत्याहुतयः ऋच्छन्ति नोत्तानम् उत्तानम् चिनुते उत्तानमित्युत्तानम् चिनुते सुवर्ग्यः सुवर्ग्योऽस्य सुवर्ग्य इति सुवर्ग्यः अस्य भवति शौर्या जुहोति चक्षुः अस्मिन् प्रति दधाति द्विर्जुहोति द्वे इति हि चक्षुषी समान्या चक्षुषी इति चक्षुषी समान्या जुहोति समानगुं हि चक्षुः समृद्ध्यै देवासुराः समृद्ध्या इति समृद्ध्यै देवासुराः संयत्ताः देवासुरा इति देवासुराः संयत्ता इति संयत्ताः आसन्ते ते वामम् वसु सन्नियदधत अदधत तद्देवाः
देवा वामभृता वामभृता वृञ्जता वामभृतेति वामभृता अवृञ्जत तत् तद्वामभृतः वामभृतो वामभृत्वम् वामभृत इति वामभृतः वामभृत्वं यत् वामभृत्वमिति वामभृतो त्वम् यद्वामभृतम् वामभृतमुपदधाति वामभृतमिति वामभृतम् उपदधाति वामम् उपदधातीत्युपदधाति वाममेव एव तया वसु यजमानः यजमानो भ्रातृव्यस्य वृङ्क्ते हिरण्यमूर्ध्नि भवति हिरण्यमूर्ध्नीति हिरण्यमूर्ध्नि भवति ज्योतिर्वै हिरण्यम् ज्योतिर्वामम् ज्योतिषैव अस्य ज्योतिर्वामम् वृङ्क्ते द्वियजुर्भवति द्वियजुः भवति प्रतिष्ठित्या इति प्रतिष्ठित्यै आपो वरुणस्य पत्नय आसन्ताः ता अभ्यध्यायत्ताः ताः समभवत् तस्य रेतः परापतत् अपतत्तत् तदियमभवत् यद्वितीयम् परापतदिति परापतत् तदसौ असावभवत् इयं वै विराडसौ विराडिति विराड् असौ स्वराडिति स्वराड् यद्विराजौ विराजावुपदधाति विराजाविति विराजौ उपदधाति मे उपदधातीत्युपदधाति इमे इमे उपधत्ते यद्वै वा असौ रेतः सिञ्चति तदस्याम् प्रतिष्ठति प्रजायते ता ओषधयो वीरुधो भवन्ति ताः अग्निरत्तियः य एवं वेद प्रैवा एव जायते अन्नादः अन्नादो भवति अन्नाद इत्यन्नादः भवति यः यो रेतस्वी स्यात् प्रथमायाम् तस्य चित्यामुभे उभे इत्युभे उपदध्यात् दध्यादिमे इमे इदिमे एवास्मै
अस्मै समीची समीचीरेतः समीची इति समीची रेतः सिञ्चतः सिञ्चतो यः यः सिक्तरेताः सिक्तरेताः स्यात् सिक्तरेता इति सिक्तरेताः स्यात् प्रथमायाम् तस्य चित्यामन्याम् उपदध्यादुत्तमायाम् उत्तमायामन्याम् उत्तमायामित्युत्तमायाम् अन्यागो रेतः रेत एवास्य अस्य सिक्तम् सिक्तमाभ्याम् आभ्यामुभयतः उभयतः परिगृह्णाति गृह्णाति संवत्सरमिति संवत्सरम् लकम् कञ्चन प्रत्यवरोहेदिति प्रति अवरोहेत् न हि मे इमेकम् इमे इतीमे कञ्चन प्रत्यवरोहतः प्रत्यवरोहतस्तत् प्रत्यवरोहत इति प्रति अवरोहतः तदेनयोर्व्रतम् व्रतम् यो वै वा अपशीर्षाणमग्निम् अपशीर्षाणमित्यपशीर्षाणम् अग्निम् चिनुते पशीर्षा अपशीर्षामुष्मिन् अपशीर्षेत्यपशीर्षा अमुष्मिन् लोके भवति यः सशीर्षाणम् चिनुते सशीर्षाणमिति सा शीर्षाणम् चिनुते सशीर्षामुष्मिन् सशीर्षेति सा शीर्षा अमुष्मिन् लोके भवति चित्तिम् जुहोमि मनसा घृतेन यथा देवा इहागमन् आगमनुवीतिहोत्राः आगमन्नित्यागमन् वीतिहोत्रावृतः वीतिहोत्रा इति वीतिहोत्राः वृथः समुद्रस्य वृथ इत्युवृथः समुद्रस्य वयुनस्य पद्मम् जुहोमि विश्वकर्मणे विश्वकर्मण इति विश्वकर्मणे विश्वाः अवर्त्यगो हविरिति इति स्वयमातृण्णामुपधाय स्वयमातृण्णामिति स्वयम् आतृण्णाम् उपधाय जुहोति उपधायेत्युपाधाय जुहोत्येतद्वै वा अग्नेः शिरः सशीर्षाणमेव सशीर्षाणमिति सा शीर्षाणम् देवाग्निम् चिनुते सशीर्षामुष्मिन् सशीर्षेति सा शीर्षा अमुष्मिन् लोके भवति
भवति यः य एवं वेद वेद सुवर्गाय वै सुवर्गायेति सुवहागाय वा एष लोकाय चीयते यदग्निः अग्निस्तस्य यथा पूर्वम् क्रियते अयथा पूर्वमित्ययथा पूर्वम् क्रियते सुवर्ग्यम् असुवर्ग्यमित्यसुवहाग्यम् अस्य तत्सुवर्ग्यः सुवर्ग्योऽग्निः सुवर्ग्य इति सुवहाग्यः चितिमुपधाय उपधायेत्युपाधाय चित्तिमचित्तिम् अचित्तिम् चिनवद्वि विद्वान् पृष्ठेव इव वीता वृजिना च मर्तान् राये च नः न स्वपत्याय देवा स्वपत्यायेति अपत्याय देवदितिम् च रास्वादितिम् उरुष्येति इति यथा पूर्वमिति यथा पूर्वम् उपधत्ते प्राञ्चमेनम् चिनुते सुवर्ग्योऽस्य सुवर्ग्य इति सुवहाग्यः अस्य भवतीति भवति विश्वकर्मेति विश्वकर्मा दिशाम् पतिः स नः पशून् पातु सः अस्मान् पातु तस्मै नमः प्रजापतिरुद्रः प्रजापतिरिति प्रजापतिः रुद्रो वरुणोऽग्निः दिशाम् पतिः स नः पशून् पातु सः अस्मान् पातु तस्मै नम एता वै देवता एतेषाम् पशूनामधिपतयस्ताभ्यः अधिपतय इत्यधिपतयः ताभ्यो वै एष आवृष्ट्यते यः पशुशीर्षाण्युपदधाति पशुशीर्षाणीति पशुशीर्षाणि उपदधाति हिरण्येष्टकाः उपदधातीत्युपदधाति हिरण्येष्टका हिरण्येष्टका इति हिरण्य इष्टकाः उपदधाति
तथात्येताभ्यः एताभ्य एव देवताभ्यः देवताभ्यो नमः नमस्करोति करोति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। गोविन्द